एकं नित्यं विमलमचलं साक्षिभूतं। भावातीतं त्रिगुणरहितं तं नमामि सद्गुरुम् परेद्यवि सोमवासरे परमहंसः प्रत्यूषे उत्थाय प्रतिदिनवत् भगवन्नामस्मरणं कुर्वन्नस्ति तदा तदा गङ्गादर्शनं कुर्वन्नस्ति प्रातः मङ्गलारात्रिकं कालीदेवालये राधाकान्तदेवालये च आरब्धमस्ति मणिः रामकृष्णस्य प्रकोष्ठे स्थण्डिले कटे संविश्य रात्रिं यापितवान् सः अपि शय्यायाः उत्थाय विविधदेवालयानां मङ्गलारात्रिकं पश्यन्नस्ति इदानीं प्रातर्विधीन् सर्वान् समाप्य परमहंसस्य समीपे आगत्य उपविष्टवान् परमहंसः इदानीं स्नानानन्तरं कालीदेवालयं गच्छन्नस्ति मणिः तम् अनुगच्छन्नस्ति परमहंसः मणिं प्रकोष्ठं कीलितुम् अवदत् कालीदेवालयम् आगतः परमहंसः अर्चकपीठे उपविश्य पुष्पं स्वीकृत्य एकैकवारं एक स्वशिरसः उपरि न्यस्यति एकैकवारं एक देव्याः पादपद्मयोः न्यस्यति अनन्तरं चामरेण देव्यै वायुं वीजितवान् तत्पश्चात् स्वप्रकोष्ठस्य समीपे आगत्य प्रकोष्ठं उद्घाटयितुं मणिम् अवदत् प्रकोष्ठं प्रविश्य स्वस्य लघुमञ्चे उपविष्टवान् इदानीं भावेन मत्तः अस्ति भगवन्नाम वदन्नस्ति मणिः एकः एव स्थण्डिले उपविष्टवानस्ति इदानीं परमहंसः गायन्नस्ति काली केन त्वां ज्ञातुं शक्यते अम्ब त्वम् अनन्तरूपिणी त्वं महाविद्या अनादिः विद्या भव बंधन हारिणी तारिणी गिरिजा गोपजा गोविंद मोहिनी सारदा वरदा नगेन्द्र ज्ञान मोक्षदा कामाख्या कामदा श्री राधा श्री